Namaskarams. In Sarga 15 of Sundarakanda, we witness a pivotal moment in the Ramayana. Hanuman discovers Sita in Ashoka Vatika. This chapter is deeply emotional, shifting from the architectural grandeur of Ravana's palace to the poignant suffering of Sita. The significance of this Sarga marks the transition from search to success. It highlights the contrast between Ravana's external opulence and Sita's internal strength, Pativratyam. It is also the first time the reader sees Sita through Hanuman's eyes, emphasizing his deep devotion to both Rama and Sita. The setting is Ashoka Vatika. Hanuman enters this Ashoka garden. He describes it as a place of immense beauty, filled with Simshiba trees and golden lotuses, artificial ponds, and sprawling mansions. The Chaitya Prasada, a magnificent circular temple supported by 1,000 pillars. पञ्चदशः सर्गः सीतादर्शनं सवीक्षमाणस्तत्रस्थो मार्गमाणश्च मैथिलीम् अवीक्षमाणश्च महीं सर्वां तामन्ववैक्षत सन्तानकलताभिश्च पादपैरुपशोभितां दिव्यगन्धरसोपेतां सर्वदः समलङ्कृतां तां सनन्दनसङ्काशां मृगपक्षिभिरावृतां हर्म्यप्रासादसम्बादां कोकिलाकुलनिस्वनां काञ्चनोत्पलपद्माभिर्वापीभिरुपशोभितां बह्वासनकुतोपेतां बहुभूमि गृहायुताम् सर्वर्तुकुसुमैरम्यां फलवद्भिश्च पादपैः पुष्पितानाम् अशोकानां श्रिया सूर्योदयप्रभां प्रतीप्तामिव तत्रस्थो मारुति समुदैक्षत निष्पत्रशाखां विगकैः क्रियमाणामिवासकृत् विनिष्पदद्भिच्छदशः चित्रै पुष्पावतंसकैः आमूलपुष्पनिचितैरशोकै शोकनाशनैः पुष्पभारातिभारैश्च स्पृशद्भिरिव मेदिनीं कर्णिकारैः कुसुमितैः किंशुकैश्च सुपुष्पितैः सदेशप्रभया तेषां प्रदीप्तैव सर्वतः पुण्णाकासप्तपर्णाश्च चम्बगोतालकास्तथा विवृद्धमूला बहवः शोभन्ते स्म सुपुष्पिताः शादकुम्भनिभा केश्चित् केशिदाग्निशिकोपमाः नीलाञ्जननिभा केश्चित् तत्र शोका सहस्रशः नन्दनं विविधोद्यानं चित्रं चैत्ररथं यथा अतिवृत्तमिवाचिन्त्यं दिव्यं रम्यं श्रियावृतं द्वितीयमिव चाकाशं पुष्पज्योतिर्गणायुधं पुष्परत्नशतैश्चित्रं पञ्चमं सागरं यथा सर्वर्तुपुष्पैर्निचितं पादपैर्मधुगन्धिभिः नानानिनादैरुद्यानं रम्यं मृगगणैर्द्विजैः अनेकगन्धप्रवहं पुण्यगन्धं मनोरमं शैलेन्द्रमिव गन्धाढ्यं द्वितीयं गन्धमादनम् अशोकवणिकायां तु तस्यां
वानरपुङ्गवः सददर्शा विदूरस्थं चैत्यप्रासादमुश्रितम् मध्ये स्तम्भसहस्रेण स्थितं कैलासपाण्डुरं प्रवालकृतसोपानं तप्तकाञ्चनवेदिकम् मुष्णन्तमिव चक्षुंषि द्योतमानमिव श्रिया विमलं प्रांशुभावद्वात् उल्लिखन्दम् इवाम्बरम्